श्रीगणेशाय नमः। अथ श्री पितृगीतम्। मार्कण्डेय उवाच। अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते। रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यते। अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः। असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां। तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते। तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते। न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य। इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरेम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धर भवानवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन्
नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्त सर्वदोषाय भक्त्यादि गुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृत् भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मी हृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्होमादिकं कुर्यात् देतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम्। लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मी नारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रो पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधे। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। मार्कण्डेय उवाच
अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यते अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम् ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते नारायणात् विधिर्जातो जातो नारायणात् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तु ते वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धरभवाणवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु
प्रलयोदकसायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मी हृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्होमादिकं कुर्यात् देतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुदे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुदे यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मी नारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रो पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुदे गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः मार्कण्डेय उवाच अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः
पिण्डान्नो निर्वपेष्यते। रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यते। अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः। असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां। तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते। तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते। न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य। इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्त सर्वदोषाय भक्त्यादि गुणदायिने
नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मी हृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्होमादिकं कुर्यात् देतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम् लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधे यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मी नारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रो पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधे गोपनात् साधनान् लोके धन्यो भवति तद्वतः मार्कण्डेय उवाच अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते रत्नवस्त्रमहायानं सर्वतो यादिकं वसो
विभवे सति विप्रेभ्य अस्मान्नुद्दिश्य दास्यते। अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः। असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणाम्। तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते। तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते। न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य। इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य
पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृत् भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मी हृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्होमादिकं कुर्यात् देतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं शुभम्। लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुदे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुदे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मी नारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रो पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुदे। गोपनात् साधनान् लोके धन्यो भवति तद्वतः